ancient Hindu mantras are believed to be so powerful that merely listening to them releases far-reaching beneficial effects. Of these, mantras chanted in the morning are believed to banish worry, calm mental processes, and augment intellectual strength. The Shastras suggest that one should awake before sunrise and meditate on the morning mantras. Such meditation is said to enhance internal peace and tranquility and establish external serenity. For all those who seek the blessings of God and wish to be protected by celestial forces, the listening or meditating on morning mantras is the way of paying homage. This superb collection of spiritual mantras, culled from various religious texts, protects and soothes the mind, body, and soul. करमध्ये सरस्वती करमूले तु गोविन्द प्रभाते करदर्शनम् समुद्रवसने देवी पर्वतस्तनमण्डले विष्णुपत्नी नमस्तुभ्यं पादस्पर्शं क्षमस्व मे। पुष्कराद्यानि तीर्थानि गंगाद्याः सरितस्तथा आगच्छन्तु पवित्राणि स्नानकाले सदा मम। गंगे च यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु। नमामि गंगे तव पादपङ्कजम् सुरासुरैर्वन्दितदिव्यरूपम् भुक्तिं च मुक्तिं च ददासि नित्यम् भावानुसारेण सदा नराणाम्। नन्दिनी नलिनी सीता मालती च मलापहा विष्णुपादाब्जसम्भूता गंगा त्रिपथगामिनी।
भागीरथी भोगवती जाह्नवी त्रिदशेश्वरी 12 नामानि स्नानकाले सदा स्मरेत्। ब्रह्मा विष्णुश्च रुद्रश्च लोकपालकीश्वरा रक्षन्तु सर्वगात्राणि ललाटे तिलकीकृते। जनः ॐ तपः ॐ सत्यम् ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ आपो ज्योतिरसोऽमृतम् ब्रह्म भूर्भुवस्वरो एकचक्रो रथो यस्य दिव्य कनकभूषितः स मे भवतु सुप्रीतः पद्महस्तो दिवाकरः। सहस्रांशो तेजो राशे जगत्पते अनुकम्पय मां भक्त्या गृहाणार्घ्यं दिवाकर। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः
प्रचोदयात्। प्रातः स्मरामि हृदि संस्फुरदात्मतत्त्वम् सच्चित्सुखम् परमहंसगतिं तुरीयम् यत्स्वप्नजागरसुषुप्तिमवैति नित्यम् तद्ब्रह्म निष्कलमहं न च भूतसङ्घः। प्रातः स्मरामि गणनाथमनाथ बन्धुम् सिन्दूरपूर परिशोभितगण्डयुग्मम् उद्दण्डविघ्न परिखण्डन चण्डदण्डम् आखण्डलादिसुरनायकवृन्दवन्द्यम्